श्री अच्युताष्टकम् अच्युताच्युत हरे परमात्मान् रामकृष्णपुरुषोत्तमविष्णो वासुदेव भगवन्ननिरुद्ध श्रीपतेशमयदुःखमशेषम् विश्वमङ्गलविभो जगदीश नन्दनन्दन नृसिंहनरेन्द्र मुक्तिदायकमुकुन्दमुरारे श्रीपतेशमयदुःखमशेषम् रामचन्द्ररघुनायकदेव दीननाथदुरितक्षयकारिन् यादवेन्द्रयदुभूषणयज्ञ श्रीपतेशमयदुःखमशेषम् देवकीर्तनय दुःखदवाग्ने राधिकारमणरम्यसुमूर्ते दुःखमोचनदयाणवनाथ श्रीपते गोपिका वदनचन्द्रचकोर नित्यनिर्गुणनिरञ्जनजिष्णु पूर्णरूप जयशङ्कर शर्व श्रीपतेशमयदुःखमशेषम् गोकुलेशगिरिधारणधीर यामुना चतटखेलनवीर नारदादिमुनिवन्दितपाद श्रीपते शमयदुःखमशेषम् द्वारकाधिपदुरन्तगुणाब्धे प्राणनाथ परिपूर्णभवारे ज्ञानगम्यगुणसागरब्रह्मन् श्रीपते शमयदुःख मशेषम् दुष्टनिर्दलनदेवदयालो पद्मनाभधरणीधरधर्मिन् रावणान्तकरमेषमुरारे श्रीपतेशमयदुःखमशेषम् अच्युताष्टकमिदम् रमणीयम् निर्मितम् भवभयम् विनिहन्तुम् यः पठे द्विषयवृत् ನಿವೃತ್ತಿರ್ಜನ್ಮಧುಖಮಖಿಲಂ ಸ ಸಜಹಾತಿ ಇತಿ ಶ್ರೀಮಶ್ ಶಂಕರಾಚಾರ್ಯ ವಿರಚಿತ ಶ್ರೀ ಅಚ್ಯುತಾಷ್ಟಕಂ ಸಾವಿರ ನಾಮಗಳಿಗೆ ಸಮಾನವಾದ ಶ್ರೀಕೃಷ್ಣನ ಇಪ್ಪತ್ತೆಂಟು ನಾಮಗಳ ದಿನನಿತ್ಯ ಪಾರಾಯಣದಿಂದ ಮನುಷ್ಯನು ಒಂದು ಕೋಟಿ ಗೋದಾನ ಒಂದು ನೂರು ಅಶ್ವಮೇಧ ಯಜ್ಞ ಮತ್ತು ಒಂದು ಸಾವಿರ ಕನ್ಯಾದಾನ ಫಲ ಸಿಗುತ್ತದೆ ಅಮಾವಾಸ್ಯೆ ಹುಣ್ಣಿಮೆ ಏಕಾದಶಿ ತಿಥಿ ಪ್ರತಿದಿನ ಪ್ರಾತಃ ಮಧ್ಯಾಹ್ನ ಸಾಯಂಕಾಲ ಈ ನಾಮಸ್ಮರಣೆಯಿಂದ ಸರ್ವ ಪಾಪಗಳು ಸಂಪೂರ್ಣ ನಾಶವಾಗುತ್ತವೆ ಶ್ರೀ ನಾಮ ಸ್ತೋತ್ರ ಅರ್ಜುನ ಉವಾಚ किं नो नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्षवकेश वा श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च च जनार्दनम् गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधम् गोवर्धनं हृषीकेशं वैकुंठं पुरुषोत्तमम् विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तकृष्णगोपालं जपतो नास्तिपातकम् कोटिप्रदानस्य कोटिप्रदानस्याश्वमेधाश्शतस्य च